ॐ रात्रिव्यख्यधायति पुरुत्रा देव्या अक्षभिः विश्वा अधिशियोधिता ओर्वप्र अमर्त्या निवतो देव्यो उद्वतः ज्योतिषा बाधते तमः निरुस्वसारमस्कृदोषसं देव्याः यति अपेतु हासते तमः सा नो अद्य यस्याः वयं नितेयामन्न विक्ष्महि वृक्षेण वसतिं वयः निग्रामहासो अभिक्षद निपत्पन्थोनि पक्षिणः निश्येनाशश्चिदर्थिनः यावयाः वृक्यम् अवृकं यवयस्तेन मोहर्म्ये अत आनः सुतराः भव उपमापि विशत्तमकृष्णं व्यक्तमस्थिता उषऋणेव यातया उपधेगा इवाकरं वृणीष्व दुहितर्दिवः रात्रिस्तोमं न जिज्ञुषेः आरात्रि पार्थिवं रजपितरप्रायुधामभिः दिव सदांसि बृहति वितिष्ठ स आत्वेषं वर्तते तमः एते रात्रिनृचसो युक्तासो नवतिर्नव अशीति संवष्टा उदाते सप्त सप्ततिः रात्रिं प्रपद्ये जननीं सर्वभूतनिवेशनीं भद्रां भगवतीं कृष्णां विश्वस्य जगतो निशां संवेशनीं संयमिनीं गृहनक्षत्रमालिनीं प्रपन्नोऽहं शिवां रात्रिं भद्रे पारमशीमहीं भद्रे पारमशीमह्यों नमः। स्तोष्यामि प्रयतो देवीः शरण्याः बहुवृचप्रियां सहस्रसंविधां दुर्गां जातवेदसे सुनवामसोमम्। शान्त्यर्थं तद्विजातीनां ऋषिभिः सोमपाश्रिताः ऋग्वेदे त्वं समुत्पन्ना रात्रि यतो नितहादिवेदः ये त्वाः देवी प्रपद्यन्ति ब्राह्मणाः हव्यवाहनीम् अविद्या बहुविद्या वासना पर्षदति दुर्गानि विश्वाः ये अग्निवर्णां शुभां सौम्यां कीर्तयिष्यन्ति ये द्विजाः तां स्थारयति दुर्गानि नावेव सिन्धुं दुरिधाद्यग्निः दुर्गेषु विषमे घोरे संग्रामे रिपुसङ्कटे अग्निचोरनिपाधेषु दुष्टगृहनिवारिणि दुर्गेषु विषमेषु त्वं संग्रामेषु वनेषु च मोहयित्वा प्रपद्यन्ते तेषां मे अभयं कुरु। केशिनी सर्वभूतानां पञ्चमीति च नाम च सा मां समानिशा देवी सर्वतः परिरक्षतु सर्वतः परिरक्षतोन्नमः। तामग्निवर्णां तपसां ज्वलन्तीं वैरोचनीं कर्मबलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये। सुतरसि तरसे नमः सुतरसि तरसे नमः। दुर्गा दुर्गेषु स्थानेषु षण्णो देवीरभिष्टये। य इमं दुर्गास्तवं पुण्यं रात्रौ रात्रौ सदा पठेत्। रात्रिकुशिकसोभरो रात्रिर्वा भारद्वाजिरात्रिस्तवो गायत्री। रात्रिः सूक्तं जपे नित्यं तत्कालमुपपद्यते। ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गी प्रचोदयात्। ॐ शान्ति शान्ति शान्तिः। ॐ।